नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगः इति तृतीयाध्यायात् समुद्धृतः प्रथमः श्लोकः अहमत्र पठामि। अर्जुनः उवाच जायसी चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। अथ श्लोकस्य पदच्छेदः। जायसी चेत् कर्मणः ते मदा बुद्धिः जनार्दन तद् किं कर्मणि घोरे मां नियोजयसि केशव। अनन्तरं श्लोकस्य अन्वयः। अर्जुनः उवाच हे जनार्दन कर्मणि बुद्धिः जायसी ते मदा चेत् केशव तद् घोरे कर्मणि किं मां नियोजयसि। अथ श्लोकस्य सारांशश्च। अर्जुनः इत्थम् उवाच भो जनार्दन कर्मणः अधिकं श्रेष्ठं भवति ज्ञानमिति भवतः मतः। तर्हि किमर्थं मां गुरुजनान् पितामहान् बन्धुजनान् च विरुद्ध्य घोरयुद्धाय भवान् प्रेरयति। श्लोकस्य सारांशः एषः एव। धन्यवादः।